नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमद वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः 40तमः श्लोकः अहमत्र पठामि। इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते यदे विमोहयत्येषः ज्ञानमावृत्य देहिनाम्। अथ श्लोकस्य पदच्छेदः। इन्द्रियाणि मनोबुद्धिः अस्य अधिष्ठानम् उच्यते येदे विमोहयति येषः ज्ञानम् आवृत्य देहिनम्। अनन्तरं श्लोकस्य अन्वयः। इन्द्रियाणि मनोबुद्धिः अस्य अधिष्ठानम् उच्यते येषः येदैः ज्ञानम् आवृत्य देहिनं विमोचयति। अन्त्ये श्लोकस्य सारांशश्च। चक्षुप्रभृतीनि इन्द्रियाणि सङ्कल्पस्वभावः मनः अध्ययनस्वरूपा बुद्धिः च कामस्य आश्रयाः सन्ति। कामश्च एदैः आश्रयैः ज्ञानमनावृत्य देहिनं मुह्यति च। धन्यवादः।